ॐ श्रीगुरुभ्यो नमः। शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानं पीताम्बरं करविराजितशङ्खचक्रं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। वद श्रीमन्नारायणीयं मद प्रथमं दशकं श्रीभगवान् महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुभवितं कालदेशाविवदिव्यं निर्मुक्तं नित्यमुक्तं निगमसदसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरूरुपुरुषात्मकं ब्रह्मतत्त्वं तत्त्वात्पादि साक्षात् गुरुभवनपुरे अन्धभाग्यं जनानाम् एवं दुर्लभ्यवन्दुयविसुलभतया हस्तालप्ते यदन्यते तन्वा वाचादिया वा भजति भज जन सूत्रदैव स्फुरेयं ये तावद्वयन्तु स्थितिधर मनसा विश्वपीडावहत्यै निःशेषात्मानमेनं गुरुभवनपुराधीशमेवाश्रयामः। तत्त्वयत्तत्प्राप्यामपरिकलनदो निर्मलं देवतावत् भूतै भूतेन्द्रियस्ते वपुरति वपुष श्रूयते व्यासवाक्यां तत्त्वच्चात्वत्याश्चदितपरसुख चित्कर्मनिर्वासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्ता बलिसुभगदमे निर्मल ब्रह्मसिन्धौ कल्लोलोलासुतुल्यं खलु विमलधरं स्वत्वमाहुस्तदात्मा कस्मानो निष्कलस्त्वं सकल इति वसत्वत् स्वच्छत्वत्कालास्देव भूमान् निर्व्यापारो विनिष्कारणम् अजभजसे यत्क्रियामीक्षणाज्ञां तेनैवोदोदिलीन प्रगतिरसति कल्पाभिकल्पादिकाले तस्या संशुद्धमांसं कममिदमतिरो दायकं तत्त्वरूपं तत्त्वं धृत्वा ददासि स्ववमगिव विभव कुण्डवैकुण्ठरूपं तत्ते प्रत्याकृताराधरललितकला यावली केलिकारं लावण्यस्यैकसारं स्मृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्गलीला निलयनमुर्धस्यन्दसन्दोगमन्दः चिञ्चच्चिन्दगानां वपुरनुलगलये मारुदागारनाथ कष्टादे सृष्टिश्रेष्ठा बहुधर भव केतवाहा जीवबाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेदीव कथं वा मधुरमधुरमिदं त्वत्त्वभू चित्रशास्त्रं नेत्रैः श्रोत्रैः चैत्तवीत्वा परमसुदतमां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पौरस्यै रणव्यर्थितानभ्यदार्थान् कामानजैस्रं वितरति परमानन्दसान्द्रां गतिं च इत्तन्निःशेषलभ्यो निरवधिकबल पारिजातो हरे त्वं सुद्रन्तं शक्रवाणी त्रिमभिलषति व्यर्थमर्तीव्रजोऽयं कारुण्यात् काममन्यं तदधि खलु परे स्वत्मतस्त्वं विशेषात् ऐश्वर्यादीशन्ये जगति परजने स्वात्ममानोऽपीश्वरस्त्वं त्वय्यच्छैरारमन्ति प्रतिपदमधुरे चेतनास्मितभाग्यः त्वञ्चात्मा राम एवेत्यतुलगुणगणाधारसौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैचोपगीतम् अङ्गासङ्गा सदासीरखिलविदसि न क्व वीरे सङ्गवार्ता। तद्वादागारवासिन् मुरहर भगवत् सप्तमुख्याश्रयेशी। इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं। नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते। अथ तृतीयं दशकं श्रीभगवद्रूपवर्णनम्। सूर्यस्पर्धिकिरीटमूर्ध्वतिलक प्रोद्भासि बालान्तरं कारुण्याकुलनेत्रमात्र असिदोल्लासं सुनासापुडं गण्डोचन्मकरावकुण्डलयुगं गण्डोज्ज्वलत्कौस्तुभं त्वद्रूपौवनमाल्यहारपटल श्रीवत्सदीभ्रं भजे। केयूराङ्गदकङ्गणोत्तमहर रत्नाङ्गुलीयङ्गित श्रीमद्बाहुसदुष्टसङ्गदगदा शङ्गारिभङ्गेरुहां काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजदच्युतिपदामूर्तिं तवाचिच्चिदं यत्रैलोक्यमगीमसोऽभिमगिदं सम्मोहनं मोहनात् कान्तं कान्तिनिदानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योदरतोऽपि सुन्दरतरं त्वत्रूमम आश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णादि विष्णो विभो। तत्तारुं मधुरात्मकं तव वपु सम्प्राप्य सम्मन्मयी सा देवी परमो सुखश्चिरधरन्नास्ते स्वभक्तेष्वपि तेनास्या भवद कष्टमच्चिद विभो त्वद्रूपमानोग्नः प्रेमस्थैर्यमदमयाद चाबलबला चाबल्यवार्तोदभूत्। लक्ष्मी तावकरामणीय हृदयेयं परवेस्तिरो रेत् अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपदे। ये त्वद्ज्ञानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वदति स्थिरैव दयितः प्रस्तावदत्तादरा। एवं भूतमनोज्ञदानवसुधा निश्चन्दसन्दोहनम् त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वतां सत्यप्रेरयते मतिं मदयते रोमाञ्जयत्यङ्गगं व्यासिञ्चत्यभिसीदपश्वविसरैरानन्दमूर्च्छोद्भवैः। एवं भूतदयायि भक्तभीदो योगस्य योगद्वयात् कर्मज्ञानमयात् पुरुषोत्तमधरो योगीश्वरैः गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषै लभ्या रमावल्लभा। निष्कामन्यतस्वधर्मचरणं यत्कर्म योगोऽभिदं तद्धूरेत्यबलय्यदौपनिषज्ञान ज्ञानोपलभ्यं पुनः त्वत्त्वा व्यक्तादया सुर्गमधरं सिद्धस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसि श्रेयसि। अध्यायासाकराणि कर्मणफलान् आश्चर्यनिर्यान्मलाः बोधे भक्तिपदे दवाप्स्यसि ददा मायन्ति किं तावदा। क्लिष्ट्वा तर्कपदे परन्तव बभूर्ब्रह्माख्यमन्ये पुनः चित्तादत्वां हृदे विषिञ्ज बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिः संवृतचरी निर्मग्नेन स्वयं चित्यन्ति विमलप्रबोधपदवीमक्लेशतत्तन्वदी। सत्यसिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसादरदाधृतधरं वादालयेदीश्वरा। इति श्रीनारायणीये श्रीभगवद्रूपवर्णनं च तृतीयं दशकं समाप्तं। नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते। अथ तृतीयं दशकं भक्तिस्वरूपवर्णनं च भक्तिप्रार्थनं च। पडन्दो नामानि प्रमदपरसिन्धो निवदितः। स्मरन्तो रूपन्ते वरदगदयन्तो गुणगदाः चरन्तो ये भक्ता स्वयि खलु रमन्ते परममोन् अगं धन्यान् मन्ये समधिगत सर्वाभिलषितान् कदक्लिष्टं कष्टं तव चरणसेवारसपरेऽपि अनासक्तं सिद्धं भवति पद विष्णो गुरुदयां भवत्पादाम्बोजस्मरणरसिको नाम निवहान् अगङ्गायं गायं गुगजनविदस्वामि विजने कृपादे जादे चेत् किमिव न किलभ्यन्तनुव्रतां मदीयक्लेशः सौगप्रशमनससा नाम कियति न के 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 लोकेऽस्मिन् शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु कूढात्मगदयाः भवत्पादाम्बोजस्मरणविरुजो नारदमुखाः चरन्ति सस्वैरं सततपरिनिर्वादपरसीत् सदानन्दद्वैता प्रसरपरिमग्ना किमपरं भवद्भक्तिस्वीदा भवतु मम सैव प्रशमयेत् अशेषक्लेशौकन्न खलु हृदि सन्देहकणिका न चेत् व्यासस्योक्ति तव च वचनं नैगमवचः भवेन्मिथ्यारध्या पुरुषवशनप्रायमखिलं भवद्भक्ति तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दत्वैदं दिशति किमतः प्रार्थमपरं विदूय क्लेशान् मे गुरुचरणयुग्मान् धृतरसं भवेच्चेत्र प्राप्तो करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयनमददे पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रबोधा दिव्यादिप्रसवचलिते मामहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रोमाञ्चो गलितबहुहर्षार्ष्णिवः यदा विस्मार्यासं ध्रुवसमभिधा परिभवान् मरुत्के आदिशा त्वयि खलु परं चोऽपि सुखिनः भवस्नेही सोगां सुभगुपरितप्येष किमिदम् अगेदिस्से मा भूद्वरद कदवारं प्रशमनान् मयान् भवद्भक्ते तं जडिति गुरु मां कंसदमना किमुक्तै भूयो विस्तव हि करुणा यावदुदियात् अगन्तावद्देव प्रगित विविधार्थ प्रलपितः पुरकृत्ये पादे वरद तवनेश यामि दिवसान् यदा शक्तिवित्तं नदिनुदि निषेवा विरचयन् इति श्रीनारायणीये भक्तिस्वरूपवर्णनं भक्तिप्रार्थनाञ्च तृतीयं दशकं समाप्तं। नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते। सर्वोपस्मरणं।